अस्य श्रीकृष्णसहस्रनामस्तोत्रमन्त्रस्य पराशर ऋषिः अनुष्टुप् छन्दः। श्रीकृष्णः परमात्मा देवता, श्रीकृष्णेति बीजं, श्रीवल्लभेति शक्तिः, शार्ङ्गीति कीलकम्, श्रीकृष्णप्रीत्यर्थे जपे विनियोगः। ॐ कृष्णः श्रीवल्लभः शार्ङ्गी विश्वक्सेनः स्वसिद्धिदः, क्षीरोदधामव्यूहेशः शेषशायी जगन्मयः, भक्तिगम्यः त्रयीमूर्तिर्भारार्धवसुधास्तुतः, देवदेवो दयासिन्धुर्देवदेव शिखामणिः, सुखभावः सुखाधारो मुकुन्दो मुदिताशयः, अविक्रियः क्रियामूर्तिरध्यात्मस्वस्वरूपवान्, शिष्टाभिलक्ष्यो भूतात्मा धर्मत्राणार्थचेष्टितः, अन्तर्यामी कलारूपः कालावयवसाक्षिकः, वसुधायासहरणो नारदप्रेरणोन्मुखः, प्रभुष्णुर्नारदोद्गीतो लोकरक्षापरायणः, रौहिणेयकृतानन्दो योगज्ञाननियोजकः, महागुहान्तर्निक्षिप्तः पुराणवपुरात्मवान्, शूरवंशैकधीशौरिः कंसशङ्काविषादकृत्, वसुदेवोल्लसच्छक्तिर्देवक्यष्टमगर्भगः, वसुदेवसुतः श्रीमान् देवकीनन्दनो हरिः, आश्चर्यबालः श्रीवत्स लक्ष्मवक्षाश्चतुर्भुजः, स्वभावोत्कृष्टसद्भावः कृष्णाष्टम्यन्तसम्भवः, प्राजापत्यर्क्षसम्भूतो निशीथसमयोदितः, शङ्खचक्रगदापद्मपाणिः पद्मनिभेक्षणः, किरीटी कौस्तुभोरस्कः स्फुरन्मकरकुण्डलः, पीतवासाघनश्यामः कुञ्चिताञ्चितकुन्तलः, सुव्यक्तव्यक्ताभरणः सूतिकागृहभूषणः, कारागारान्धकारघ्नः पितृप्राग्जन्मसूचकः, वसुदेवस्तुतः स्तोत्रं तापत्रयनिवारणः, निरवध्यः क्रियामूर्तिर्न्यायवाक्यनियोजकः, अदृष्टचेष्टः कूटस्थो धृतलौकिकविग्रहः, महर्षिमानसोल्लासो महीमङ्गलदायकः, सन्तोषितसुरव्रातः साधुचित्तप्रसादकः, जनकोपाय निर्दिष्टा देवकीनयनोत्सवः, पितृपाणिपरिष्कारो मोहितागाररक्षकः, स्वशक्तयुद्धाटिताशेष कपाटः पितृवाहकः, शेषोरगभणक्षत्रः शेषोक्ताख्यासहस्रकः, यमुनापूरविध्वंसी स्वभासोद्भासितव्रजः, कृतात्मविद्याविन्यासो योगमायाग्रसम्भवः, दुर्गानिवेदितोद्भावो यशोदातल्पशायकः, नन्दगोपोत्सवस्फूर्तिर्व्रजानन्दकरोदयः, सुजातजातकर्मश्रीर्गोपीभद्रोक्तिनिर्वृतः, अलीकनिद्रोपगमः पूतनास्तनपीडनः, स्तन्यातपूतनप्राणः पूतनक्रोशकारकः, विन्यस्तरक्षगोधूलिर्यशोदाकरलालितः, नन्दाघ्रातशिरोमध्यः पूतनासुगतिप्रदः, बालः पर्यङ्कनिद्रालुर्मुखार्पितपदाङ्गुलिः, अञ्जनस्निग्धनयनः पर्यायाङ्कुरितस्मितः, लीलाक्षस्तरलालोकः शकटासुरभञ्जनः, द्विजोदितस्वस्त्ययनो मन्त्रभूतजलाप्लुतः, यशोदोत्सङ्गपर्यङ्को यशोदामुखवीक्षकः, यशोदास्तन्यमुदितस्त्रिणावर्तादिदुस्सह, तृणावर्तासुरध्वंसी मातृविस्मयकारकः, प्रशस्तनामकरणो जानुचङ्क्रमणोत्सुकः, व्यालम्बिचूलिकारत्नो घोषगोपप्रहर्षणः, स्वमुखप्रतिबिम्बार्थी ग्रीवव्याघ्रनखोज्ज्वलः, पङ्कानुलेपरुचिरो मांसलोरुकटीतटः, कृष्टजानुकरद्वन्द्वः प्रतिबिम्बानुकारकृत्, अव्यक्तवर्णवाग्वृत्तिः स्मितलक्ष्यरदोद्गमः, धात्रीकरसमालम्बी प्रस्खलच्चित्रचङ्क्रमः, अनुरूपवयस्याढ्यश्चारुकौमारचापलः, वत्सपुच्छसमाकृष्टो वत्सपुच्छविकर्षणः, विस्मारितान्यव्यापारो गोपगोपीमुदावः, अकालवत्सनिर्मुक्ता व्रजव्याक्रोशसुस्मितः, नवनीतमहाचोरो दारकाहारदायकः, पीठोलूखलसोपानः क्षीरभाण्डविभेदनः, शिक्यभाण्डसमाकर्षी ध्वान्तागारप्रवेशकृत्, भूषारत्नप्रकाशाढ्यो गोप्युपालम्भभर्त्सितः, परागधूसराकारो मृद्भक्षणकृतिक्षणः, बालोक्त
भागवतमृत्कथारम्भो मित्रान्तर्गूढविग्रह कृत्सन्त्रासलोलाक्षो जननी प्रत्ययावह मातृदृश्यात्तवदनो वक्त्रलक्ष्यचराचरः यशोदालालितस्वात्मा स्वयं स्वाच्छन्द्यमोहनः सवित्रीस्नेहसंश्लिष्टः सवित्रीस्तनलोलुपः नवनीतार्थनाप्रह्वो नवनीतमहाशनः मृषाकोपप्रकम्पोष्ठो गोष्ठाङ्गणविलोकनः दधिमन्थघटीभेत्ता किङ्किणीक्वणसूचितः हेयङ्गवीनरसिको मृषाश्रुश्चौर्यशङ्कितः जननी श्रमविज्ञाता दामबन्धनियन्त्रितः दामाकल्पश्चलापाङ्गो गाढोलूखलबन्धनः आकृष्टोलूखलोऽनन्तः कुबेरसुतशापवित् नारदोक्तिपरामर्शी यमलार्जुनभञ्जनः धनदात्मजसङ्घुष्टो नन्दमोचितबन्धनः बालकोद्गीतनिरतो बाहुक्षेपोदितप्रियः आत्मज्ञो मित्रवशगो गोपीगीतगुणोदयः प्रस्थानशकटारूढो वृन्दावनकृतालयः गोवत्सपालनैकाग्रो नानाक्रीडापरिच्छदः क्षेपणीक्षेपणप्रीतो वेणुवाद्यविशारदः वृषवत्सानुकरणो वृषध्वनिविडम्बनः नियुद्धलीलासंहृष्टः कूजानुकृत्कोकिलः उपात्तहंसगमनः सर्वजन्तुरुतानुकृत् भृङ्गानुकारी दध्यन्न चोरो वत्सपुरःसरः बलिबकासुरग्राही बकतालुप्रदाहकः भीतगोपार्भकाहूतो बकचञ्चुविदारणः बकासुरारिर्गोपालो बालो बालाद्भुतावः बलभद्रसमाश्लिष्टः कृतक्रीडानिलायनः क्रीडासेतुनिधानज्ञः प्लवङ्गोत्प्लवनोद्भुतः कन्दुकाक्रीडनोलुप्तनन्दादिभववेदनः सुमनोऽलङ्कृतशिरः स्वादुस्निग्धान्नशिक्यभृत् गुञ्जाप्रालम्बनच्छन्नः पिञ्चैरलकवेशकृत् वन्याशनप्रियः शृङ्गारवाकारितवत्सकः मनोज्ञपल्लवोत्तंसा पुष्पस्वेच्छात्तषट्पदः मञ्जुषिञ्जितमञ्जीराचरणः करकङ्कणः अन्योन्यशासनः क्रीडापटुः परमकैतवः प्रतिध्वानप्रमुदितः शाखाचतुरचङ्क्रमः अगदानवसंहर्ता व्रजविघ्नविनाशनः व्रजसञ्जीवनः श्रेयो निधिर्दानवमुक्तिदः कालिन्दीपुलिनासीनः सह भुक्तव्रजार्भकः कक्षाजठरविन्यस्तवेणुर्वल्लभचेष्टितः भुजसन्ध्यन्तरन्यस्तशृङ्गवेत्रः शुचिस्मितः वामपाणिस्थदध्यन्न कबलः कलभाषणः अङ्गुल्यन्तरविन्यस्तफलः परमपावनः अदृश्यतर्णकान्वेषी वल्लवार्भकभीतिः अदृष्टवत्सपव्रातो ब्रह्मविज्ञातवैभवः गोवत्सवत्सपान्वेषी विराट्पुरुषविग्रह स्वसङ्कल्पानुरूपार्थो वत्सवत्सपरूपधृक् यथा वत्सक्रियारूपो यथा स्थाननिवेशनः यथा व्रजार्भकाकारो गोगोपिस्तन्यपः सुखी चिराद्वलोहितोदान्तो ब्रह्मविज्ञातवैभवः विचित्रशक्तिर्व्यालीना सृष्टगोवत्सवत्सपः ब्रह्मत्रपाकरो धात्रीस्तुतः सर्वार्थसाधकः ब्रह्म ब्रह्ममयो व्यक्तस्तेजो रूपः सुखात्मकः निरुक्तं व्याकृतिर्व्यक्तो निरालम्बनभावनः प्रभविश्रुरतन्त्रीको देवपक्षार्थरूपधृक् अकामः सर्ववेदादिरणीयस्थूलरूपवान् व्यापी व्याप्यः कृपाकर्ता विचित्राचारसम्मतः छन्दोमयः प्रधानात्मा मूर्ता मूर्तिद्वयाकृतिः अनेकमूर्तिरक्रोधः परः प्रकृतिरक्रमः सकलावरणोपेतः सर्वदेवो महेश्वरः महाप्रभावनः पूर्ववत्सवत्सपदर्शकः कृष्णयादव गोपालो गोपालोकनहर्षितः स्मितेक्षाहर्षितब्रह्मा भक्तवत्सलवाक्प्रियः ब्रह्मानन्दाश्रुधौताङ्घ्रिर्लीला वैचित्रकोविदः बलभद्रैकहृदयो नामाकारितगोकुलः गोपालबालको भव्यो रज्जुयज्ञोपवीतवान् वृक्षच्छायाहता शान्तिर्गोपोत्सङ्गोपबर्हणः गोपसंवाहितपदो गोपव्यजनवीजितः गोपगानसुखोन्निद्रः श्रीरामार्जितसौहृदः सुनन्दसुहृदेकात्मा सुबलप्राणरञ्जनः तालीवनकृतक्रीडो
गोपिकाकृतमज्जनः प्रलम्बबाहुरुत्फुल्ल पुण्डरीकावतंसकः विलासललितस्मेर गर्भलीलावलोकनः स्रग्भूषणानुलेपाढ्यो जनन्युपहितान्नभुक् वरशय्याशयो राधा प्रेमसल्लापनिर्वृतः यमुनातटसञ्चारी विशार्दव्रजहर्षदः कालीयक्रोधजनकः वृद्धा हि कुलवेष्टितः कालिया हि फणारङ्गनटः कालीयमर्दनः नागपत्नीसुतिप्रीतो नानावेशसमृद्धिकृत् अविश्वक्तदृगात्मेशः खदृगात्मस्तुतिप्रियः सर्वेश्वरः सर्वगुणः प्रसिद्धः सर्वसात्वतः अकुण्ठधामा चन्द्रार्कदृष्टिराकाशनिर्मलः अनिर्देश्य गतिर्नागवनितापतिभैक्षदः स्वाङ्घ्रिमुद्राङ्कनागेन्द्र मूर्धा कालीयसंस्तुतः अभयो विश्वतश्चक्षुः स्तुतोत्तमगुणः प्रभुः अहमात्मा मरुत्प्राणः परमात्मा द्युशीर्षवान् नागोपायनहृष्टात्मा हृदोत्सारितकालीयः बलभद्रसुखालापो गोपालिङ्गननिर्वृतः दावाग्निभीतगोपाल गोप्ता दावाग्निनाशनः नयनाच्छादन क्रीडा लम्पटो नृपचेष्टितः काकपक्षधरः सौम्यो बलवाहककेलिमान् बलघातितदुर्धर्ष प्रलम्बो बलवत्सलः मुञ्जाटव्यग्निशमनः प्रावृत्कालविनोदवान् शिलान्यस्तानभृत्तेत्य संहर्ता शाद्वलासनः सदा गोपिकोद्गीतः कर्णिकारावतंसकः नटवेषधरः पद्ममालाको गोपिकावृतः गोपीमनोहरापाङ्गो वेणुवादनतत्परः विन्यस्तवदनाम्भोजश्चारुशब्दकृताननः बिम्बाधरार्पितोदार वेणुर्विश्वविमोहनः व्रजसंवर्णितश्राव्य वेणुनादः श्रुतिप्रियः गोगोपगोपीजन्मेप्सुर्ब्रह्मेन्द्राद्यभिवन्दितः गीतस्नुतिसरित्पूरो नादनर्तितबर्हिणः रागपल्लवितस्थाणुर्गीतानमितपादपः विस्मारिततृणग्रास मृगो मृगविलोभितः व्याघ्रादिहिंस सहज वैरहर्तासु गायनः गाढोदीरितगोवृन्द प्रेमोत्कर्णिततर्णकः निष्पन्दयान ब्रह्मादिवीक्षितो विश्ववन्दितः शाखोत्कर्णशकुन्तौघश्छत्रायितबलाहकः प्रसन्नः परमानन्दश्चित्रायितचराचरः गोपिकामदनो गोपीकुचकुङ्कुममुद्रितः गोपिकन्याजलक्रीडा हृष्टो गोप्यंशुकाप्रियः स्कन्धारोपितगोपस्रग्वासः कुन्दनिभस्वितः गोपीनेत्रोत्पलशशी गोपिकायाचितांशुकः गोपीनमस्क्रियादिष्टा गोप्येककरवन्दितः गोप्यञ्जलिविशेषार्थी गोपक्रीडाविलोभितः शान्तवासस्फुरद्गोपी कृताञ्जलिरघापः गोपीकेलिविलासार्थी गोपी सम्पूर्णकामदः गोपस्त्री वस्त्रदो गोपी चित्तचोरः कुतूहली वृन्दावनप्रियो गोप बन्धुर्यज्वान्नयाचिता यज्ञेशो यज्ञभावज्ञो यज्ञपत्न्यभिवाञ्छितः मुनिपत्नी वितीर्णान्न तृप्तो मुनिवधूप्रियः द्विजपत्न्यभिभावज्ञो द्विजपत्नीवरप्रदः प्रतिरुद्ध सती मोक्षप्रदो द्विजविमोहिता मुनिज्ञानप्रदो यज्वस्तुतो वासवयागवित् पितृप्रोक्तक्रियारूप शक्रयागनिवारणः शक्रामर्षकरः शक्रवृष्टिप्रशमनोन्मुखः गोवर्धनधरो गोप गोवृन्दत्राणतत्परः गोवर्धनगिरिच्छत्र चण्डदण्डभुजार्गलः सप्ताहविधृताद्रीन्द्रो मेघवाहनगर्वः भुजाग्रोपरि विन्यस्तक्ष्माधरक्ष्माभृदच्युतः स्वस्थानस्थापितगिरिर्गोपी दध्यक्षतार्चितः सुमनः सुमनो वृष्टिहृष्टो वासववन्दितः कामधेनुपयः पुराभिषिक्तः सुरभिस्तुतः धराङ्घ्रिशोरधीरो मा धर्मगोप्ता मनोमयः ज्ञानयज्ञप्रियः शास्त्रनेत्रः सर्वार्थसारथिः एरावतकरानीत वियद्गङ्गाप्लुतो विभुः ब्रह्माभिषिक्तो गोगोप्ता सर्वलोकशुभङ्करः सर्ववेदमयो मग्ननन्दान्वेषि पितृप्रियः वरुणोदीरितात्मेक्षा कौतुको वरुणार्चितः वरुणानीतजनको गोपज्ञातात्मवैभवः स्वर्लोकालोकसंहृष्ट गोपवर्गत्रिवर्गदः
ब्रह्महृद्गोपितो गोपद्रष्टा ब्रह्मपदप्रदः शरच्चन्द्रविहारोत्कः श्रीपतिर्वशकोक्षमः भयापहो भर्तृरुद्ध गोपिकाध्यानगोचरः गोपिकानयनास्वाद्यो गोपीनर्मोक्तिनिर्वृतः गोपिकामानहरणो गोपिकाशतयूथपः वैजयन्ती सदा कल्पो गोपिकामानवर्धनः गोपकान्तासु निर्देष्टा कान्तो मन्मथः स्वात्मास्य दत्तताम्बूलः हरितोत्कृष्टयौवनः वल्लवीस्तनसप्ताक्षो वल्लवी प्रेमचारितः गोपीचेलाञ्चलासीनो गोपीनेत्राब्जषट्पदः रासक्रीडा समासक्तो गोपीमण्डलमण्डनः गोपीहेममणिश्रेणिमध्येन्द्रमणिरुज्ज्वलः विद्याधरेन्दुशापघ्नः शङ्खचूडशिरोहरः शङ्खचूडशिरोरत्नः सम्प्रीणितबलो नघः अरिष्टारिष्टकृद्दुष्टकेशिदैत्यनिषूदनः सरसस्मितमुखः सुस्थिरो विरहाकुलः सङ्कर्षणार्पितप्रीतिरक्रूरध्यानगोचरः अक्रूरसंस्तुतो गूढो गुणवृत्त्युपलक्षितः प्रमाणगम्यस्तन्मात्रा भयविबुद्धितत्परः सर्वप्रमाणप्रमधिः सर्वप्रत्ययसाधकः पुरुषश्च प्रधानात्मा विपर्यासविलोचनः मधुराजनसंवीक्ष्यो रजकप्रतिघातकः विचित्राम्बरसंवीतो मालाकारवरप्रदः कुब्जा वक्रत्वनिर्मुक्ता कुब्जा यौवनदायकः कुब्जाङ्गरागसुरभिः कंसकोदण्डखण्डनः धीरः कुवलयापीडामर्दनः कंसभीतिकृत् दन्तिदन्तायुधोरङ्गत्रासकोमल्लयुद्धवित् चाणूरहन्ता कंसारिर्देवकी हर्षदायकः वसुदेवपदानम्रः पितृबन्धविमोचनः उर्वीभयापहो भूप उग्रसेनाधिपत्यदः आज्ञास्थितः शचीनाथः सुधर्मानयनक्षमः आद्योद्विजातिसत्कर्ता शिष्टाचारप्रदर्शकः सान्दीपनिकृताभ्यस्तविद्याभ्यासैकधिः सुधिः गुर्वभीष्टक्रियादक्षः पश्चिमोदधिपूजितः हतपञ्चजनप्राप्त पाञ्चजन्योऽयमार्चितः धर्मराजजयानीत गुरुपुत्र उरुक्रमः गुरुपुत्रप्रदशास्ता मधुराजसभासदः जामदग्न्यसमभ्यर्च्यो गोमन्तगिरिसञ्चरः गोमन्तदावशमनो गरुडानीतभूषणः चक्राद्यायुधसंशोभी जरासन्धमदापः श्रीगालावनिपालग्नः श्रीगालात्मजराज्यदः विध्वस्तकालयवनो मुचुकुन्दवरप्रदः आज्ञापितमहाम्भोधिर्द्वारकापुरकल्पनः द्वारकानिलयो रुक्मीमानहन्ताय दुद्वः रुचिरो रुक्मिणीजानिः प्रद्युम्नजनकः प्रभुः अपाकृतत्रिलोकार्तिर्निरुद्ध पितामहः अनिरुद्धपदान्वेषी चक्री गरुडवाहनः बाणासुरपुरीरोद्धा रक्षाज्वलनयन्त्रजित् धूतप्रमथसंरम्भो जितमाहेश्वरज्वरः षट्चक्रशक्तिनिर्जेता भूतवेतालमोहकृत् शम्भुत्रिशूलजिच्छम्भु जृम्भणः शम्भुसंस्तुतः इन्द्रियात्मेन्दुहृदयः सर्वयोगेश्वरीश्वरः हिरण्यगर्भहृदयो मोहावर्तनिवर्तनः आत्मज्ञाननिधिर्मेधा कोशस्तन्मातृरूपवान् इन्द्रोऽग्निवदनः कालनाभः सर्वागमाध्वगः तुरीय सर्वधी साक्षी द्वन्द्वारामात्मदूरगः अज्ञातपारो वश्य श्रीरव्याकृतविहारवान् आत्मप्रदीपो विज्ञानमात्रात्मा श्रीनिकेतनः बाणबाहुवनच्छेत्ता महेन्द्रप्रीतिवर्धनः अनिरुद्धनिरोधज्ञो जलेशारितगोकुलः जलेश विजयी वीरः सत्राजिद्रत्नयाचकः प्रसेनान्वेषणोद्युक्तो जाम्बवद्रितरत्नदः जितक्षराजतनया हर्ता जाम्बवती प्रियः सत्यभामा प्रियः कामः शतधन्वशिरोहरः कालिन्दीपतिरक्रूर बन्धुरक्रूररत्नदः कैकेयी रमणो भद्रा भर्ता नाग्नजितीधवः माद्री मनोहरः शैव्या प्राणबन्धुरुक्रमः सुशीला दयितो मित्र विन्दा नेत्रमहोत्सवः लक्ष्मणा वल्लभो रुद्ध प्राग्ज्योतिषमहापुरः
सुरपाशावृतिच्छेदी मुरारिः क्रूरयुद्धवित् हयग्रीवशिरोहर्ता सर्वात्मा सर्वदर्शनः नरकासुरविच्छेत्ता नरकात्मजराज्यरः पृथ्वीस्तुतः प्रकाशात्मा हृद्यो यज्ञफलप्रदः गुणग्राही गुणद्रष्टा गुणस्मात्मा विभूतिमान् कविर्जगदुपद्रष्टा परमाक्षरविग्रह प्रपन्नपालनो माली महद्ब्रह्मविवर्धनः वाच्यवाचकशक्त्यर्थः सर्वव्याकृतसिद्धिदः स्वयं प्रभुरनिर्वेद्य स्वप्रकाशश्चिरन्तनः नादात्मा मन्त्रकोटिशो नानावादनिरोधकः कन्दर्पकोटिलावण्यः परार्थैकप्रयोजकः अमरीकृतदेवौघः कन्यकाबन्धमोचनः षोडशस्त्रीसहस्रेशः कान्तः कान्तामनोभवः क्रीडारत्नाचलाहर्ता वरुणच्छत्रशोभितः चक्राभिवन्दितः शक्रजननीकुण्डलप्रदः अदितिप्रस्तुतस्तोत्रो ब्राह्मणोद्दुष्टचेतनः पुराणसंयमी जन्मा लिप्तः षड्विंशकोऽर्थदः यशस्य नीतिराद्यन्तरहितः सत्कथाप्रियः ब्रह्मबोधः परानन्दः पारिजातापहारकः पौण्ड्रकप्राणहरणः काशीराजनिषूदनः कृत्यागर्वप्रशमनो विचक्रवधदीक्षितः कंसविध्वंसनः साम्ब जनकोडिम्भकादनः मुनिर्गोप्ता पितृवरप्रदः सवनदीक्षितः रथी सारथ्यनिर्दिष्टा फाल्गुनः फाल्गुनिप्रियः सप्ताब्धिस्तम्भनोद्भातो हरिः सप्ताब्धिभेदनः आत्मप्रकाशपूर्णः श्रीरादिनारायणेक्षितः विप्रपुत्रप्रदश्चैव सर्वमातृसुतप्रदः पार्थविस्मयकृत्पार्थ प्रणवार्थप्रबोधनः कैलासयात्रासुमुखो बदर्याश्रमभूषणः घण्टाकर्णक्रियामौढ्यात् तोषितो भक्तवत्सलः मुनिवृन्दादिभिर्ध्येयो घण्टाकर्णवरप्रदः तपश्चर्यापरश्चिरवासः पिङ्गजटाधरः प्रत्यक्षीकृतभूतेशः शिवस्तोता शिवस्तुतः कृष्णा स्वयंवरालोक कौतुकी सर्वसम्मतः बलसंरम्भशमनो बलदर्शितपाण्डवः यतिवेशार्जुनाभीष्टदायी सर्वात्मगोचरः सुभद्रा फाल्गुनोद्वाह कर्ता प्रीणित फाल्गुनः खाण्डव प्रीणितार्चिष्मान्मयदानवमोचनः सुलभो राजसूयार्ह युधिष्ठिरनियोजकः भीमार्दितजरासन्धो मागधात्मजराज्यदः राजबन्धननिर्मुक्ता राजसूयाग्रपूजनः चैर्याद्यसहनो भीष्मस्तुतः सात्वतपूर्वजः सर्वात्मार्थसमाहर्ता मन्दराचलधारकः यज्ञावतार प्रह्लाद प्रतिज्ञाप्रतिपालकः बलियज्ञसभाध्वंसी दृप्तक्षत्रकुलान्तकः दशग्रीवान्तको जेता देवती प्रेमवल्लभः सर्वावतारधिष्ठाता वेदबाह्यविमोहनः कलिदोषनिराकर्ता दशनामादृढव्रतः अमेयात्मा जगत्स्वामी वाग्मी चैद्यशिरोहरः द्रौपदी रचितस्तोत्रः केशवः पुरुषोत्तमः नारायणो मधुपतिर्माधवो दोषवर्जितः गोविन्दः पुण्डरीकाक्षो विष्णुश्च मधुसूदनः त्रिविक्रमस्त्रिलोकेशो वामनः श्रीधरः पुमान् ऋषिकेशो वासुदेवः पद्मनाभो महाह्रदः दामोदरश्चतुर्व्यूह पाञ्चालीमानरक्षणः साल्वघ्नः समरश्लाघी दन्तवक्त्रनिबर्हणः दामोदरप्रियसखा पृथुकास्वादनप्रियः घृणी दामोदरः श्रीदो गोपी पुनरवेक्षकः गोपिकामुक्तिदो योगी दुर्वासस्तृप्तिकारकः अभिज्ञातव्रजाकीर्ण पाण्डवालोकनो जयी पार्थसारथ्यनिरतः प्राज्ञः पाण्डवदूत्यकृत् विदुरातिथ्यसन्तुष्टः कुन्ती सन्तोषदायकः सुयोधनतिरस्कर्ता दुर्योधनविकारवित् विदुराभिष्टुतो नित्यो वाश्रेयो मङ्गलात्मकः पञ्चविंशतितत्त्वेशश्चतुर्विंशतिदेहभाक् सर्वानुग्राहकः सर्वदाशार्हः सततार्चितः अचिन्त्यो मधुरालापः साधुदर्शी दुरासदः मनुष्यधर्मानुगतः कौरवेन्द्रक्षयीक्षिता
उपेन्द्रो दानवाराति रुरुगीतो महद्युतिः ब्रह्मण्यदेवः श्रुतिमान् गोब्राह्मणहिताशयः वरशीलः शिवारम्भः सुविज्ञानविमूर्तिमान् स्वभावशुद्धः सन्मित्रः सुशरण्यः सुलक्षणः धृतराष्ट्रगतो दृष्टिप्रदः कर्णविभेदनः प्रतोदधृग्विश्वरूप विस्मारितधनञ्जयः सामगानप्रियो धर्मधेनुर्वर्णोत्तमो व्ययः चतुर्युगक्रियाकर्ता विश्वरूपप्रदर्शकः ब्रह्मबोधपरित्राता पार्थो भीष्मार्थचक्रभृत् अर्जुनायास विध्वंसी कालदंष्ट्राविभूषणः सुजातानन्तमहिमा स्वप्नव्यापारितार्जुनः अकारसन्ध्याघटनश्चक्रान्तरितभास्करः दुष्टप्रमथनः पार्थ प्रतिज्ञापरिपालकः सिन्धुराजशिरः पातस्थानवक्ता विवेकदृक् सुभद्राशोकहरणो द्रोणोत्सेकादिविस्मृतः पार्थमन्युनिराकर्ता पाण्डवोत्सवदायकः अङ्गुष्ठाक्रान्तकौन्तेय रथः शक्तो हि शीर्षजित् कालकोपप्रशमनो भीमसेन जयप्रदः अश्वत्थामवधायास त्रात पाण्डुसुतः कृती इशिकास्त्रप्रशमनो द्रोणिरक्षाविचारणः पार्थापहारितद्रोणिचूडामणिरभङ्गुरः धृतराष्ट्रपरामृष्ट भीमप्रतिकृतिस्मयः भीष्मबुद्धिप्रदः शान्तः शरच्चन्द्रनिभाननः गदाग्रजन्मा पाञ्चाली प्रतिज्ञापरिपालकः गान्धारीकोपदृग्गुप्त धर्मसूनुरनामयः प्रपन्नार्तिभयच्छेत्ता भीष्मशल्यव्यधावः शान्तः शान्तनवोदीर्ण सर्वधर्मसमाहितः स्मारिता ब्रह्मविद्यार्थप्रीतपार्थो महास्रवित् प्रसाद परमोदारो गाङ्गेय सुगतिप्रदः विपक्षपक्षक्षयकृत् परीक्षित् प्राणरक्षणः जगद्गुरुर्धर्मसूनोर्वाजिमेधप्रवर्तकः विहितार्थाप्तसत्कारो मासकात्परिवर्ततः उत्तङ्कहर्षदात्मीय दिव्यरूपप्रदर्शकः जनकावगतः सूक्त भारतः सर्वभावनः असोढयादवोद्रेको विहिताप्तादिपूजनः समुद्रस्थापिताश्चर्य मुसलो वृष्णिवाहकः मुनिशापायुधः पद्मासनादित्रिदशार्थितः वृष्टिप्रत्यवहारोत्कस्वधामगमनोत्सुकः प्रभासालोकनोद्युक्तो नानाविधनिमित्तकृत् सर्वयादव संसेव्य सर्वोत्कृष्टपरिच्छदः वेलाकाननसञ्चारी वेलानिलहितश्रमः कालात्मा यादवोऽनन्तः स्तुतिः सन्तुष्टमानसः द्विजालोकनसन्तुष्टः पुण्यतीर्थमहोत्सवः सत्काराह्लादिताशेष भूसुरस्सुरवल्लभः पुण्यतीर्थाप्लुतः पुण्यः पुण्यदस्तीर्थपावनः विप्रसात्कृतगोकोटिशतकोटिसुवर्णदः स्वमायमोहिताशेष वृष्णिवीरो विशेषवित् जलजायुधनिर्देष्टा स्वात्मा वेशितयादवः देवताभीष्टवरदः कृतकृत्यः प्रसन्नधीः स्थिरशेषायुतबलः सहस्रफणिवीक्षणः ब्रह्मवृक्षवरच्छायासीनः पद्मासनस्थितः प्रत्यगात्मा स्वभावार्थः प्रणिधानपरायणः व्याधेषु विद्धपूज्यङ्घ्रिर्निषादभयमोचनः पुलिन्दस्तुतिसन्तुष्टः पुलिन्दसुगतिप्रदः दारुकार्पितपार्थादिकरणीयोक्तिरीशिता दिव्यदुन्दुभिसंयुक्तः पुष्पवृष्टिप्रपूजितः पुराणः परमेशानः पूर्णभूमा परिष्टुतः पतिराद्यः परं ब्रह्म परमात्मा परात्परः श्रीपरमात्मा परात्परः ॐ नमः इति फलश्रुतिः इदं सहस्रं कृष्णस्य नाम्नां सर्वार्थदायकम् अनन्तरूपी भगवान् व्याख्यातारौ स्वयंभुवे तेन प्रोक्तं वसिष्ठाय ततो लब्ध्वा पराशरः व्यासाय तेन सम्प्रोक्तं शुको व्यासादवाप्तवान् तच्छिष्यैर्बहुभिर्भूमौ ख्यापितं द्वापरे युगे कृष्णाज्ञया हरिहरः कलौ प्रख्यापयद्विभुः इदं पठति भक्त्या यः शृणोति च समाहितः स्वसिद्ध्यै प्रार्थयन्त्येनं तीर्थक्षेत्रादिदेवताः प्रायश्चित्तान्यशेषाणि नालं यानि व्यपोहितुं तानि पापानि नश्यन्ति सकृदस्य प्रशंसनात्
ऋणत्रयविमुक्तस्य श्रोतस्मार्तानुवर्तिनः ऋषिस्त्रिमूर्तिरूपस्य फलं विन्देदिदं पठन् इदं नाम सहस्रं यः पठत्येतत् शृणोति च शिवलिङ्गसहस्रस्य सप्रतिष्ठाफलं लभेत् इदं किरीटी संजप्य जये पाशुपतास्त्रभाक् कृष्णस्य प्राणभूतः सन् कृष्णं सारथिमाप्तवान् द्रौपद्या दमयन्त्या च सावित्र्या च सुशीलया दुरितानि जितान्येतज्जपादाप्तं च वाञ्छितं किमिदं बहुना शंसन्मानवो मोदनिर्भरः ब्रह्मानन्दमवाप्यान्ते कृष्णसायुज्यमाप्नुयात् इति कृष्णसहस्रनामस्तोत्रम् सम्पूर्णम्।